आदौ हैरण्यगर्भी तनुमविकल जीवात्मिकामास्थितस्त्वं जीवत्वं प्राप्य माया गुणगणकचितो वर्तसे विश्वयोने तत्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन चित्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हे त्वमेव सत्त्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन्ने भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि प्रोद्धते दुर्निवारा चित्तं तावद्गुणाश्च ग्रथितमिह मितस्तानि सर्वाणि रोद्धुं तुर्ये त्वय्येकभक्तिः शरणमिति भवान् हंसरूपी न्यगादीते सन्ति श्रेयांसि भूमांस्यपि रुचिभिदया कर्मिणां निर्मितानि क्षुद्रा नन्दाश्च शान्ता बहुविधगतयः कृष्णतेभ्यो भवेयुः त्वञ्चाचक्यातसख्ये ननु महिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदः केन वा स्यात् त्वद्भक्त्या तुष्टबुद्धे सुखमिह चरतो विच्युताशस्य चाशाः सर्वास्युः सौख्यमय्यः सलिलकुहरगस्येव तौ यैकमय्यः सोऽयं कल्विन्द्रलोकं कमलजभवनं योगसिद्धीश्च हृद्याः नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीकः त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रिया शान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरि दारुप्रपञ्चं त्वद्भक्त्योगे तदैव प्रदहति दुरितं दुर्मदः क्वेन्द्रियाणां चित्तार्द्रीभावमुच्चैर्वपुषि च पुलकं हर्षबाष्पञ्च हित्वा चित्तं शुद्ध्येत् कथं वा किमु बहु तपसा विद्यया वीतभक्तेः त्वद्घातास्वादसिद्धाञ्जनसततमरीमृज्य मानोऽयमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तथाभ्यस्तया तर्ककोट्या ध्यानं ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्रन्यस्ताक्षः पूरकाद्यैर्जितपवनपतश्चित्तपद्मन्त्ववाञ्चम् ऊर्ध्वाग्रं भावयित्वा रविविदु शिखिनः संविचिन्त्योपरिष्टात्रस्तं भावये त्वां सजलधरश्यामलं कोमलाङ्गम् आनीलस्नश्नकेशं ज्वलितमकरसत् कुण्डलं मन्दहासस्यन्दार्द्रं कौस्तुभश्रीपरिगतवनमालोरु हाराभिरामं श्रीवत्साङ्कं सुबाहुं मृदुल सदुदरं काञ्चनश्छायशेलं चारुस्निग्धोरुमम्बोरुहललितपदं भावयेऽहं
भवन्तं सर्वाङ्गेष्वङ्गरङ्गत्कुतुकमति मुहुर्धारयन्नीशचित्तं तत्राप्येकत्र युञ्जे वदनसरसिजे सुन्दरे मन्दहासे तत्रालीनं तु चेतः परमसुखचिदद्वैतरूपे वितन्वन्ने अन्यन्नो चिन्तयेयं मुहुरिति समुपारूढयोगो भवेयम् इत्थं त्वध्यानयोगे सति पुनरणिमाद्यष्ट संसिद्धयस्ताः दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेयुर्मुरारे त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदं नाद्रिये कामयेऽहं त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात् श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्दचिन्मयने शरणं श्रीचोट्टानिक्कर भगवती अम्मये शरणं नारायण अखिलगुरोर्भगवन्नमस्ते।